नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्यस्य सम्पूर्णं ऋणं 6 लक्षकोटिसङ्ख्यायाम् अतिशीघ्रं धावति। अतीतवर्षे जनवरी मासस्य खाताम् अनुसृत्य ऋणबाध्यता 4.22 कोटि रूप्यकाणि आसीत्। अस्मिन् वर्षे स्वीक्रियमाणं ऋणमपि मिलित्वा एव एषा संख्या 6 लक्षं कोटि रूप्यकेषु आगच्छन्ति। अद्यतनवर्षे 40 कोटि रूप्यकाणि ऋणरूपेण स्वीकर्तुं केन्द्रसर्वकारेण अनुमतिः दत्ता च। कोळिकोड वयनाड समाजो परस्परं सम्बन्धुं नूतन रज्जुमार्गः रोपवे याथार्थे भविष्यति। अडिवारं देशादारभ्य लक्किडिदेशपर्यन्तं 3.67 किलोमीटर् दूरे शताधिककोटिरूप्यकाणि व्ययीकृत्य एव नूतन रोपवे मार्गः आगच्छति। दक्षिणभारतस्य आयततमं रज्जुमार्गः भवत्येषः। वनविस्मयं वयनाड शैलमार्ग सौन्दर्यं च आस्वाद्य 15 निमेषे प्रत्यागन्तुं शक्यते। धन्यवादः।